प्रियाणां त्वा प्रियपतिको हवामहे निधीनां त्वा निधिपतिको हवामहे वसो मम आर्यादिप्रथमा त्वमजादिप्रथमा गायत्री तुष्टुप्यगत्यमुष्टुपन्ध्या सह प्रियतुष्टिहागवसोजेभिः सम्यं त्वा त्रिपदाशास्त्रदुपदा श्रीपदाशास्त्र कर्मदा विचन्दाचार्चन्दा सूचिभिः सम्यं त्वा सह सोमाः सह चन्द्रस आवृतः सह प्रमाणिकया सप्तदेव्याः पूर्वे गां पन्थामनुदृश्यधीरा अन्वादेभिरेरत्यो नरस्मिन्ना जाग्रतो घोरमुदैति दैवन्तः सुप्तस्य तथैवैति दूरं क्रमं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमसो येन कर्माण्यमसो मणिगिणो जगे गिणवन्ति विदधे कुधीराः जलपूर्वं चक्षमन्तः प्रजानं तन्मे मनः शिवसङ्कल्प